हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 29तमं दिनम्। अग्रिमं वार्तिकं पश्यामः। अत्र प्रादुः ढोढ्ये शैष्येषु इत्येतद् वार्तिकम्। अत्र किमुच्यते? प्रात् ततः परं पञ्चशब्दाः तत्र निगदिताः सन्ति। क्रमशः पठामः। इदानीं प्रात् इत्युक्ते प्रा इति उपसर्गात् इति अर्थः। प्रा उपसर्गात् इति अर्थः प्रात्। पुनः तत्र क्रमशः अत्र प्रात् ऊह अनन्तरम् ऊढ एवं पञ्चशब्दाः सन्ति। वयं क्रमशः पश्यामः। यत्र एते पञ्चशब्दाः प्रा उपसर्गात् परं भवन्ति तदानीं तत्र वृद्धिसन्धिः भवति इति तत्र अर्थः। प्रथमम् उदाहरणं पश्यामः। तत्र प्रादुः ढोढ्ये तत्र ऊह इति शब्दः। तत्र ऊह इति शब्दः प्रा प्लस् ऊह इत्यत्र प्रौह इति रूपं प्रौहः इति शब्दप्रयोगः। अत्र ऊह इत्यस्य अर्थः तर्कः अथवा ऊहा इति अर्थः भवति। अतः प्र ऊह इत्यत्र प्रौह इति रूपसिद्धिः। तद्वदेव ऊढ इत्यत्रापि प्र ऊढ इत्यत्र प्रौढ इति रूपम्। अत्र वह धातोः गह्यन्तरूपम् ऊढ इति भवति। प्रौढ इति रूपं। प्रौढशब्दं प्रायशः वयं जानीमः। अनन्तरम् अग्रे ऊढि अत्रापि वह धातोः तिन् प्रत्ययः भावार्थे कृतः वर्तते। अत्र हूढि अत्र प्रौढि इति रूपसिद्धिः भवति। प्रौढि इत्युक्ते सामर्थ्यम् इत्यपि अर्थः तत्र भवति। अनन्तरम् अग्रे पदद्वयम् एष इति एकं पदं। तत्र प्र एष प्रैष इति रूपम्। अत्र एष इत्यस्य अर्थः गमनम् इति अर्थः। प्रकर्षेण गमनम् इति प्रैषः इति अर्थः। तद्वत् एष्य इत्यत्रापि प्र एष्य इत्यत्र प्रैष्य इति रूपम्। अत्र एष्य इत्यत्र इत्यस्य अर्थः यदस्माभिः प्रेष्यते तत् प्रैष्यम्। तथापि अर्थः भवति। अन्यः अपि अर्थः भवति। प्रैष्यः इत्युक्ते सेवकः इत्यपि अर्थः भवति। अस्तु, इदानीम् अत्र पश्यामः चेत् प्र ऊह प्रौह, प्र ऊढ प्रौढ, प्र ऊढि प्रौढि, प्र एष प्रैष, प्र एष्य प्रैष्य एवं रूपाणि भवन्ति। So here we have some popular words like praudha, praudhi and all. Agre vayam itopi ekam vartikam pashyamah. अत्र विशेषः कश्चन वर्तते। अत्र ऊढ अयं शब्दः अवः धातोः ता प्रत्ययान्त शब्दः। वहनं कृतः इति अथवा वहनं इत्यर्थे ऊढ इति शब्दः भवति। अथवा ता प्रत्ययः भवति चेत् अत्र ऊढवान् इति भूतकाले अपि तावत् प्रत्यये भूतकाले ऊढवान् इत्यपि भवति। अश्वः भारम् अथवा गर्दभः भारम् ऊढवान् इति प्रयोगं कर्तुं शक्नुमः। तत्र ऊढवान् तत्रापि ऊढशब्दः वर्तते ऊढवान् इत्यत्रापि। परन्तु तत्र अस्य वार्तिकस्य प्रसक्तिः न भवति। यतः एतद् वार्तिकं तु साक्षात् एतेभ्यः शब्देभ्यः एव अस्य वार्तिकस्य प्रसक्तिः भवति। परन्तु यत्र यत्र एते शब्दाः अन्येषु शब्देषु क्वचित् मध्ये मध्ये यत्र अवयवत्वेन दृश्यते तदानीम् अस्य वार्तिकस्य प्रयोगः न भवति। यत्र साक्षात् सम्पूर्णतया अस्य शब्दस्य प्रयोगः यत्र दृश्यते तत्रैव अस्य वार्तिकस्य अस्य वार्तिकस्य प्रयोजनम् अथवा कार्यं भवति। उदाहरणं प्रौढवान् इत्यत्र ऊढवान् प्रा प्लस् ऊढवान् इति भवति। तत्र तु गुणसन्धिः एव भवति। प्रौढवान् इत्येव भवति। तत्र प्रौढवान् इति असाधुरूपम्। तद्वदेव प्रेष्यन् पुनः प्रेषितः अनन्तरं प्रेष्टं तत्रापि एतादृशमेव।
अतः तत्र साक्षात् एष एष्य एते शब्दाः न सन्ति। अत्र एष्ट एवं भिन्नशब्दाः भिन्नरूपम् अस्ति इति कारणेन तत्र अस्य वार्तिकस्य प्रसक्तिः न भवति। चेत् मध्ये प्रैष्य इत्यस्य कः अर्थः? प्रैष्य इति चेत् तत्र यद् वस्तु यद् अस्माभिः प्रेष्यते तत् प्रैष्यम् इति तत्र विवरणम्। अस्तु, अग्रिमम् अन्तिमं वार्तिकम् एकं पश्यामः। ऋते च तृतीया समासे इति तृतीयं वार्तिकं वर्तते। एतद् अन्तिमं नास्ति, चतुर्थं वार्तिकम् इति चिन्तयामः। अनन्तरं ऋते इति शब्दः यदा उत्तरपदे भवति तदपि उत्तरपदे तृतीया समासे यत्र भवति तत्र वृद्धिसन्धिः भवति, परन्तु यत्र समासः न भवति अथवा यत्र तृतीया समासः न भवति तत्र वृद्धिसन्धिः न भवति। एकम् उदाहरणं पश्यामः। अत्र सुखेन ऋतः, अत्र ऋतशब्दस्य कः अर्थः? गतः इति अर्थः। अतः सुखेन ऋतः इति सुखेन गतः। तत्र कथं सुख ऋत, अत्र तृतीया तत्पुरुषसमासः वर्तते। सुखेन ऋतः इत्यत्र अत्र सुख ऋत इत्यत्र गुणसन्धिः न भवति। अत्र यदा गुणसन्धिः क्रियते तदानीम् अरादेशः भवति, अतः सुकर्तः इति स्यात्। परन्तु अत्र तृतीया समासे ऋतशब्दः अस्ति इति कारणेन तत्र वृद्धिसन्धिः भवति, अतः सुखार्थ इति आरादेशः भवति। अत्र सुखेन ऋतः, अत्र प्रश्नः आसीत् चाट् मध्ये कश्चन। तत्र ऋते इति विना अर्थे भवति इति तत्र प्रश्नः आसीत्, परन्तु अत्र ऋते इति अव्ययमपि अस्ति। तत्र तस्य अर्थः विना इति अर्थः। जलात् ऋते जीवनं न अशक्यम् इत्यत्र जलात् ऋते तत्र अव्ययप्रयोगः, परन्तु सः तदव्ययम् अत्र न उच्यते। अत्र ऋते इत्यत्र ऋत इत्यस्य सप्तमी एकवचनान्तं रूपम्, अतः ऋत इत्यस्य गत इति अर्थः। गते च तृतीया समासे एवं तत्र अर्थः, परन्तु तत्र गत इति शब्दार्थः न स्वीकरणीयः, परन्तु अत्र ऋते इति ऋतशब्दमेव वयं स्वीकुर्मः। अतः ऋते इति शब्दः ऋत इति शब्दस्य सप्तमी एकवचनान्तं रूपम्। अतः यत्र ऋतशब्दः उत्तरपदत्वेन तृतीया समासे भवति तत्र वृद्धिसन्धिः भवति। उदाहरणं सुखेन ऋतः इत्यत्र सुख ऋत इत्यत्र पुनः अकार अकारयोः गुणसन्धिः एव स्यात् आरादेशे कृते, परन्तु तत्र आर् आदेशः करणीयः, वृद्धिसन्धिः करणीयः यतः अनेन वार्तिकेन। अतः सुखेन ऋतः इत्यत्र सुखार्थः इति रूपं, पुनः दुःखेन ऋतः इत्यत्रापि दुःखऋत इत्यत्र अकार अकारयोः आरादेशः भवति, अतः दुःखार्थः इति रूपम्। पुनः पीडया ऋतः, तत्रापि पीडा ऋत इत्यत्रापि आकार अकारयोः आरादेशः पीडार्थः इति रूपम्। पुनः तत्र मोदेन ऋतः, मोदऋत मोदार्थः इति रूपम्। एवं वयं दृष्टवन्तः। अग्रे यत्र समासः न भवति तत्र कथं भवति, अथवा यत्र तृतीया समासः न भवति। उदाहरणं परमः ऋतः, अत्र तु कर्मधारयसमासः। अत्र कथं भवति? परम ऋत इत्यत्र अत्र वृद्धिसन्धिः न भवति, गुणसन्धिः एव भवति, अतः अरादेशः एव भवति, तेन परमर्थः इति रूपम्। यत्र परमेण ऋतः इति तृतीया समासः भवति तत्र परमार्थः स्यात्, परन्तु अत्र तृतीया समासः नास्ति इति कारणेन अत्र अरादेशः एव भवति, अतः परमर्थः इति रूपम्। पुनः सुखेन इतः इत्यत्र अत्र कः विशेषः? अत्र ऋतशब्दः नास्ति,
अत्र इतः इति अन्यः कश्चन शब्दः तत्र अयं नियमः नास्ति अत्र पुनः यथा पूर्वं तत्र गुणसन्धिः एव भवति सुखेन इतः इत्यत्रापि सुख इत सुखेतः इति रूपं पुनः तत्र सुखेन ऋतः अत्र कः विशेषः अत्र समासः एव नास्ति यद्यपि सुखेन ऋतः इति तृतीया तत्पुरुषसमासवत् अस्ति तथापि अत्र समासः न कृतः अत्र यथा सामान्य सन्धिः एव वर्तते संहिता एव वर्तते तत्र तु यथा पूर्वं गुणसन्धिः एव भवति अतः सुखेन ऋतः इत्यत्रापि सुखेनर्थः इति रूपम् अत्र उभयोः अपि अर्थः समानः सुखार्थः अथवा सुखेनर्थः उभयत्रापि समानः एव अर्थः परन्तु अत्र सुखार्थः इत्यत्र समासः कृतः अत्र सुखेनर्थः इत्यत्र समासः न कृतः एवं तत्र भेदः वर्तते. So there are many words we are learning as part of these 5 artikams. It may be a little confusing because already the eti edat so that sutram itself little heavy. We have all the complex forms and we also have 5 artikams on it. Astu dhanyavadah vayam punaha milshyamah.